अथ षष्ठः सर्गः। पुनरेवाब्रवीत् प्रीतो राघवं रघुनन्दनम्। अयमाख्याति ते राम सचिवो मन्त्रिसत्तमः। हनुमान्यन्निमित्तं त्वं निर्जनं वनमागत। लक्ष्मणेन सह भ्रात्रा वसतश्च वने तव। रक्षसापहृता भार्या मैथिलीजनकात्मजा त्वयाभियुक्ता रुदति लक्ष्मणेन च धीमता। अन्तरं प्रेप्सुना तेन हत्वा गृध्रं जटायुषं भार्याभियोगजं दुःखं प्रापितस्तेन रक्षसा। भार्याभियोगजं दुःखं न चिरात्त्वं विमोक्ष्यसे। अहं तामानयिष्यामि नष्टां वेदश्रुतिमिव। रसातले वा वर्तन्तीं वर्धन्तीं वा नवस्तले। अहमानीयदास्यामि तव भार्यामरिन्दम। इदं तथ्यं मम वच स्त्वमवेहि च राघव। न शक्या सा जरयितुमपि सेन्द्रैः सुरासुरैः। तव भार्या महाबाहो भक्ष्यं विषकृतं यथा। त्यज शोकं महाबाहो तां कान्तामानयामि ते। अनुमानात्तु जानामि मैथिली सा न संशयः। ह्रियमाणा मया दृष्टा रक्षसा रौद्रकर्मणा। क्रोशन्ति राम रामेति लक्ष्मणेति च विस्वरम्। स्फुरन्ति रावणस्याङ्के पन्नगेन्द्रबधूर्यथा। आत्मना पञ्चमं मां हि दृष्ट्वा शैलतले स्थितम्। उत्तरीयं तया त्यक्तम् शुभान्याभरणानि च। तान्यस्माभिर्गृहीतानि निहितानि च राघव। आनयिष्याम्यहं तानि प्रत्यभिज्ञातुमर्हसि। तमब्रवीत्ततो रामः सुग्रीवं प्रियवादिनम्। आनयस्व सखे शीघ्रं किमर्थं प्रविलम्बसे। एवमुक्तस्तु सुग्रीवः शैलस्य गहनां गुहां प्रविवेश ततः शीघ्रं राघवप्रियकाम्यया। उत्तरीयं गृहीत्वा तु सतान्याभरणानि च। इदं पश्येति रामाय दर्शयामास वानरः। ततो गृहीत्वा वासस्तु शुभान्याभरणानि च। अभवद्बाष्पसंरुद्धो निहारेणेव चन्द्रमाः। सीतास्नेहप्रवृत्तेन स तु बाष्पेण दूषितः। हा प्रियेति रुदन्धैर्य मुत्सृज्यो न्यपतत्क्षितौ। हृदि कृत्वा स बहुशः स्तमलङ्कारमुत्तमम्। निशश्वासभृशं सर्पो विलस्थ इव रोषितः। अविच्छिन्नाश्रुवेगस्तु सौमित्रिं प्रेक्ष्य पार्श्वतः। परिदेवयितुं दीनं रामः समुपचक्रमे। पश्य लक्ष्मणवैदेह्या सन्त्यक्तं ह्रियमाणया। उत्तरीयमिदं भूमौ शरीराद्भूषणानि च। साद्वलिन्यां ध्रुवं भूम्यां सीतया ह्रियमाणया। उत्सृष्टं भूषणमिदं तया रूपं हि दृश्यते। एवमुक्तस्तु रामेण लक्ष्मणो वाक्यमब्रवीत्। नाहं जानामि केयूरे नाहं जानामि कुण्डले। नूपुरे त्वभिजानामि नित्यं पादाभिवन्दनात्।
ततस्तु राघवो वाक्यम् सुग्रीवमिदमब्रवीत्। ब्रूहि सुग्रीवकम् देशम् ह्रियन्ती लक्षिता त्वया, रक्षसा रौद्ररूपेण मम प्राणप्रिया हृता। क्व वावसति तद्रक्षो महद्व्यसनदम् मम, यन्निमित्तमहम् सर्वान् नाशयिष्यामि राक्षसान्। हरता मैथिलीम् येन माम् च रोषयता ध्रुवम्, आत्मनो जीवितान्ताय मृत्युद्वारमपावृतम्। मम दयिततमाहृतावनात् मम दयिततमाहृतावनात् रजनिचरेण विमथ्य येन सा, कथय मम रिपुं तमद्य वै प्लवगपते यमसन्निधिं नयामि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे षष्ठः सर्गः।